ओम परमात्मने नमः। श्रीमद् भगवद गीता प्रथम अध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं गूढं दुर्योधनस्तदा आचार्यम् उपसंयम्य राजा वचनम् अब्रवीत् पश्यैतान् पाण्डुपुत्राणाम् आचार्यमहति च माम् गूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र सुरामहेश्वासा भीमार्जुन समायुधे युयुधान विराटश्च द्रुपदश्च महारथः दृष्टैकेतुश्च केतानः काशीराजस्य वीर्यवान् पुरोहित कुन्तिभोजश्च शैवश्च नरपुङ्गवः युधामन्यश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाय तन्निबोधत्युत्तमम् नायका मम सैन्यस्य संगर्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च मृत्युञ्जयः अश्वत्थामाभिकर्णश्च सोमदत्तिर्जयद्रथः अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तो भवन्तः सर्व एव हि तस्य संजनयन् हर्षं पुरो वृद्धः पितामहः सिंहनादं विनोद्योच्चये शङ्खं दद्मौ प्रतापवान् ततः शङ्खस्य भेदस्य प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तमूलमभवत् ततः शेतैर्युक्ते महति सङ्गमे स्थितो माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदर्शितः पञ्चजन्यं ऋषिकेश देवदत्तं धनञ्जयः पौण्ड्रं दोग्म
मुहुर्मुहुर्महाशङ्खं भीमकर्माविकोदरः अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वरश्च शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्वकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्खान् दद्मो पृथक् पृथक् सघोषधात्रराष्ट्राणां हृदयानि व्यधारय नभश्च पृथिवीं चैव तुमुलो वनुनानयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युते यावदेतान्निरीक्ष्येऽहं युद्धकामानवस्थितान् क्वचिन्मया सह युद्धव्यम् अस्मिन् रणसमुद्यमे युत्सामाननवीक्ष्याय य एते अत्र समागताः धास्त्रराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्म द्रोण प्रमुखतः सर्वेषां च महिषितान् उवाच पार्थ पश्येतान् समवेतान् कुरुनीते तत्र पश्यस्थितान् पार्थ पितॄणां पितामहान् अष्टाजन्मकुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् स्वैरांश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धुनवस्थितान् कृपया परयाविष्ट विषेदन्निदमब्रवीत् अर्जुन उवाच दृष्टे मान् स्वजनान् कृष्ण युयुत्सुन् समवस्थितान् छिदन्ति मम गात्राणि मुखं च परिशुष्यते बिभर्तुश्च शरीरे मे रोमहर्षश्च वायते गण्डीवं संस्कृते हस्तात् तच्चैव परिदध्यते न च शुक्लमभ्यस्तात् भ्रमतीव च मे मनः
निमित्तानि च पश्यामि विपरीतानि केशव न च स्वयमुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्णं न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च तयिनोऽवस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलः श्वशुरः पौत्राः शल्याः सम्बन्धिनस्तथा एतन्न हन्तुमिच्छामि ज्ञातोऽपि मधुसूदन ओऽपि त्रैलोक्यराज्यस्य इतः किं न महि कृते नियतधार्तराष्ट्रान्नः का प्रीतिः सज्जनार्दन पापमेवाश्रयेद्स्मान् हत्यैताननततायिनः तस्मान्नाहं वयं हन्तो भ्रातृराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव यद्यपि न पश्यन्ते लोभः पहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ते कुलधर्मः सनातनः धर्मे नष्टे कुलकृतस्नम् अधर्माभिभवत्युत्तरम् अधर्माभिभवात् कृष्ण प्रदुष्यन्ते कुलस्त्रियः त्रिषु दृष्टासु वञ्चेयः जायते वर्णशङ्करः शङ्करो नरकावैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरितै कुलज्ञानां वर्णसंकारकारकै उत्साद्यन्ते जातिधर्मः कुलधर्मश्च शाश्वतः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति तुन्नशुश्रूषम् अहो बत महत्पापं कर्तुं व्यवसिता वयम् यद् राज्यसुखलोभेन हन्तुं स्वजनमुद्धताः यदि मामपतेकारम् अशस्त्रं शस्त्रपाणयः धास्त्रराष्ट्रारणे अन्न स्तन्मे खेमतरं भवेत्
सञ्जय उवाच एवमुक्तार्जुन शङ्खे रथोपस्थ उपाविशन् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः। ॐ हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्।